ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् स्नापयामि नमः उपचारम्यों देवो घ्राणं परमेश्वर करिष्यामि नमः कल्याण हेतवे गंगा गोदावरी देवाः वयश्रीजन्नाथाः या देवो विराटे गंगा दक्षिणः स्नापयामि नमः उपचारम्यों स्नापयामि नमः संतानोपाय दुर्गं स्नापयामि नमः उपचारं देव ग्रहाणां परं स्नापयामि ओम अजरिक्रावणाकारिष्यनाः जिष्णुरसस्यवाजिनाः सुराविनमुखाग्रह प्रणायाङ्गोसितारिष ओम विदार्थेः नमः स्नापयामि नमः दधिरवेण स्नापयामि नमः ओम पंचामृतेन स्नापयामि निवेदयामि नमः ओम विदार्थेः नमः ओम संतानकृष्णाय वासुदेवाय देवकीनन्दनाय नन्दगोपकुमाराय गोविन्दाय नमो नमः संतानगोपालाय नमः संतानगोपालाय एतेनां नम्यकृतेन स्नापयामि गौरी ओम हरियं ददारमिन्द्रं अवितारमिन्द्रः अवयवे शुभवंशरमिन्द्रः हरिपुण्यं समर्पयामि स्नापयामि नमः पुनः सुभवकेन स्नापयामि नमः ददारमिन्द्रं अवितारमिन्द्रः अवयवे शुभवंशरमिन्द्रः स्नापयामि दयामि नमः